ओम गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अद्य आत्मनः निरूपणम् इति द्रव्येषु इदम् अत्यन्तं मुख्यमस्ति। ज्ञानाधिकरणमात्मा सद्विविधः जीवात्मा परमात्मा चेति तत्रेश्वरः सर्वज्ञः परमात्मा एक एव जीवस्तु प्रतिशरीरं भिन्नो विभुर्नित्यश्च इति तर्कसंग्रहः। तत्र ज्ञानस्य अधिकरणं नाम आश्रयः, तथा च ज्ञानाधिकरणत्वम् अथवा ज्ञानवत्वं, गन्धवत्वं यथा वा पृथिव्याः लक्षणं तद्वत् ज्ञानवत्वम् इदम् आत्मनः लक्षणं भवति। तत्रापि समवायसम्बन्धेन ज्ञानं विद्यते इति वक्तव्यम्। यथा वा गन्धः अपि समवायसम्बन्धेनैव पृथिव्यां विद्यते, तद्वदेव ज्ञानादिकमपि समवायसम्बन्धेनैव आत्मनि विद्यते इति तदपि अत्र वक्तव्यं भवति। अहं सुखी इत्यादि मनोजन्य प्रत्यक्षवेद्यः आत्मा, अहं सुखी अहं दुःखी अहं जानामि इत्यादि स्थलेषु एतादृश प्रत्यक्षं तु मन इन्द्रियेण जायते। तत्र सुखी इत्यत्र सुखविशिष्टतया किञ्चित् ज्ञायते। तत्र सुखं भिन्नं सुखविशिष्टं भिन्नं, तदेव च सुखाश्रयः भवति। तदेव च प्रकृते अहम् इति शब्देनापि स एव पदार्थः उच्यते, स एव भवति आत्मा। ज्ञानं नाम न केवलं ज्ञानम्, अपि तु ज्ञानं सुखं दुःखम् इच्छा द्वेषः प्रयत्नः धर्मः अधर्मः भावनाख्यसंस्कारः इति एते गुणाः आत्मनि विद्यन्ते। सः नित्यज्ञानरूपः इति वेदान्तिनः, नाम आत्मा ज्ञानस्वरूपः इति वेदान्तिनाम् अभिप्रायः। ज्ञानस्वरूपः इति, किन्तु नैयायिकानां मते ज्ञानस्वरूपः नास्ति, ज्ञानमेव आत्मा इति वेदान्तिनां पक्षः। सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि वाक्यैः ज्ञानस्वरूपः एव आत्मा इति उच्यते। किन्तु नैयायिकैस्तु न आत्मा ज्ञानरूपः, किन्तु ज्ञानरूपस्य गुणस्य आश्रयः नाम तस्य अधिकरणम् इति उच्यते इति वदन्ति। यथा गन्धस्य आश्रयः पुष्पं न तु गन्ध एव पुष्पं, यथा वा शुक्लरूपस्य आश्रयः पटः न तु शुक्लरूपमेव पटः, एवं ज्ञानस्य आश्रयः आत्मा न तु ज्ञानमेव आत्मा इति उच्यते। तस्मात् ज्ञानाधिकरणत्वम् आत्मनः लक्षणं, ज्ञानमात्मनि च समवायसम्बन्धेन विद्यते वर्तते इति उच्यते। न केवलं ज्ञानमस्ति इत्याशयः, अपि तु ज्ञानं ज्ञानवत् नाम ज्ञानमिव सुखं दुःखम् इच्छा द्वेषः प्रयत्नः धर्मः अधर्मः संस्कारः, संस्कारेष्वपि तत्र संस्कारः त्रिविधः इत्युच्यते। तत्रापि भावनाख्यसंस्कारः, भावना इति यः संस्कारः विद्यते सः प्रकृते संस्कारः आत्मनि इति एते गुणाः आत्मनि वर्तन्ते। एते सर्वेऽप्यात्मनि समवायसम्बन्धेन वर्तन्ते इति भवतु इदं लक्षणं सञ्जातं। किन्तु किम् आत्मा नाम कः? किं शरीरमेव आत्मा? बहुत्र अहम् अहम् इति यदा भवति प्रत्ययः तदा शरीरमेव इति भाति अस्माकं। तत् अहं नाम कः इत्युक्तौ शरीरविशिष्टः कश्चन पदार्थः, किन्तु शरीरमेव वा इति तत्र संशयः भवति। तस्य स्वरूपं किमिति तथा सम्यक् नैव ज्ञायते तदा। अत एव तस्य विषये विचारः क्रियते। शरीरातिरिक्त आत्मसाधनम् इति, नाम शरीरं न आत्मा। अहं मम शरीरमिति उच्यते, न तु अहम् इत्यनेन शरीरम् उच्यते। यदा शरीरे कुत्रचित् वेदना इत्युक्तौ हस्ते वेदना इत्युच्यते। यदि हस्तः एव, हस्तः नाम किं? शरीरस्य अवयवः। यदि स एव आत्मा स्यात् तर्हि मम वेदना इति न भवेत्, नाम मम वेदना इति भवेत्, हस्ते वेदना इति न स्यात्। किन्तु हस्ते वेदना इति कुत्र वेदना इत्युक्तौ हस्ते वेदना इति खलु उच्यते। अतः अत्र उच्यते शरीरमेव न आत्मा किन्तु शरीरात् अन्यः, तस्मात् भिन्नः एव भवति। यदि शरीरमेव आत्मा स्यात् तर्हि कः क्लेशः शरीरस्यैव आत्मत्वाङ्गीकारे इति चेदुच्यते। यदि शरीरमेव आत्मा स्यात् तर्हि शरीरनाशे आत्मापि नश्येत्, आत्मनः अपि नाशः भवेत्। भवतु आत्मनः नाशः, तेन को दोषः इति चेत्
यदि आत्मनः नाशः स्यात् तर्हि कृतस्य हानम् अकृतस्य अभ्यागमश्च प्रसज्येत। कृतहान अकृताभ्यागमप्रसङ्गः इति स्यात्। कृतहानः कृतस्य हानम् अकृतस्य अभ्यागमः नाम किम् इति चेत् इदं प्रायः पूर्वं समाप्तं खलु? आं महोदय, समाप्तम्। आत्मा समाप्ता खलु? आं महोदय। ओ तर्हि मनोनिरूपणमेव खलु कर्तव्यम्? आम्। मया विस्मृतं। भवतु तर्हि भवतु तर्हि मनसः एव भवतु। किमस्ति? सुखाद्युपलब्धिसाधनमिन्द्रियं मनः तच्च प्रत्यात्मनियतत्वात् अनन्तं परमाणुरूपं नित्यञ्च इति। सुखादि उपलब्धिसाधनमिन्द्रियं मनः इति। आकाशादि आत्मपर्यन्ताः चत्वारः पदार्थाः विभवः नित्याश्च। विभवः नाम किं? विभुपदार्थः नाम कः? विभुपदार्थः नाम सर्वत्र व्यापृतः इति पूर्वमुक्तः। विभुः नाम सर्वत्र व्यापृतः, नित्यः च। आकाशादि आत्मपर्यन्तं, आकाश काल दिगात्मपर्यन्तं सर्वमपि विभुः अस्ति एवं नित्यश्च। अन्तिमं यदस्ति तद्भवति मनः, द्रव्यम्। इदन्तु अणुरूपम्। अणु नाम परमाणुः यथा तद्वत् अत्यन्तं सूक्ष्मम् अस्ति। अनन्तं नित्यं चेदम्, अस्याप्युत्पत्तिर्नास्ति नाशोऽपि नास्ति। एवमेव चक्षुरादि बाह्येन्द्रियाणि अनित्यानि पञ्चभूतेषु अन्तर्भूतानि। बाह्येन्द्रियाणि तु अनित्यानि, इदन्तु अन्तरिन्द्रियं। मनस्तु अन्तरिन्द्रियम्, अन्तरम् इन्द्रियं पृथक् पदार्थः नित्यञ्च। तथा च इन्द्रियेषु इदं नित्यम् इन्द्रियं भवति, अन्तरिन्द्रियम् इति च उच्यते। बाह्येन्द्रियम् अन्तरिन्द्रियम् इति इन्द्रियाणां भेदः विद्यते। मन अतिरिक्तानि इन्द्रियाणि बाह्येन्द्रियाणि इति कथ्यन्ते, मनस्तु अन्तरिन्द्रियम् इति कथ्यते। इदं तदपेक्षया भिन्नं नित्यञ्च। मनः आत्मगतानां ज्ञानेच्छा सुखदुःखानां प्रत्यक्षं जनयति। ज्ञान इच्छा सुखदुःखादि प्रत्यक्षे मनसः तत्र इन्द्रियत्वं। मनोरूपेन्द्रियेणैव अस्माभिः ज्ञान सुखदुःखेच्छानाम् अनुभवः क्रियते इत्यतः तत्र मनः अत्यन्तम् उपयुज्यते। एवमेव इदमपि इन्द्रियैरपि यदा विषयस्य ज्ञानम् अपेक्षते तदापि आत्मा मनः अत्यन्तम् अपेक्षते। यतः यदि यथा वा इन्द्रियस्य विषयेण सह संयोगः अपेक्षते, यथा चक्षुरिन्द्रियेण घटस्य प्रत्यक्षम् अपेक्षितं चेत् तत्र घटद्रव्येण सह चक्षुरिन्द्रियस्य सन्निकर्षः अपेक्षते। यथा तद् चक्षुरिन्द्रियस्य घटेन सह सन्निकर्षः अपेक्षते, तद्वदेव चक्षुरिन्द्रियस्य मनसापि सन्निकर्षः अपेक्षते। अन्यथा किं भवति? तत्र मनसः इन्द्रियमनस्संयोगः यदि न स्यात् तर्हि तदापि प्रत्यक्षं न स्यात्। तथा च इदम् अत्यन्तं प्रसिद्धं खलु कक्ष्यासु उच्यते, पाठ्यते चेदपि केचन शृण्वन्ति केचन न शृण्वन्ति, किन्तु सर्वेपि तत्र भवन्ति। तर्हि ये न शृण्वन्ति तेषां विषये का स्थितिरित्युक्तौ तत्र तेषाम् इन्द्रियमनस्संयोगो नास्ति। अन्यत्र मनाभूवं नाश्रौषम् इति एव उच्यते। तथा च इन्द्रियमनस्संयोगः तत्र न भवति इति ज्ञायते। तथा च बाह्येन्द्रियैरपि प्रत्यक्षे जननीये मनसः तत्र अत्यन्तम् अपेक्षा विद्यते। मनोरूपेन्द्रियेण तु अपेक्षते, मन इन्द्रियेण तु यत् प्रत्यक्षं जननीयं नाम ज्ञानादिविषयकं तत्र तु अवश्यं तत्र इन्मनसः अपेक्षा अस्ति इत्यतः सर्वेषाम् इन्द्रियाणां तत्र उपकारी भवति मनः इति वक्तुम् अपि शक्यते। मनः आत्मगतानां ज्ञानेच्छा सुखदुःखानां प्रत्यक्षं जनयति। ज्ञानादिगुणैः सह आत्मस्वरूपमपि मनः गोचरयति नाम विषयीकरोति इत्यर्थः। नाम आत्मविषयकप्रत्यक्षं प्रत्यपि मनः कारणं भवति इत्युच्यते। यथा अहं सुखी, अहं दुःखी, अहमिदं जानामि, इच्छामि इत्यादि। अत्र अहम् इत्यादिना आत्मा विषयीक्रियते। तर्हि सः आत्मा केनेन्द्रियेण ज्ञायते? मनोरूपेन्द्रियेण इति नैयायिकैरुच्यते।
ज्ञानादिकं विहाय केवलम् अहमिति ज्ञानं कदापि नोत्पद्यते। कदाचित् अहम् इति केवलमस्ति वा? नास्ति। किमर्थं नास्ति इत्युक्तौ आत्मनः सर्वदा ज्ञानादिविशिष्टतयैव प्रत्यक्षविषयत्वम् इति नियमः अस्ति। अतः केवलस्य आत्मनः नाम ज्ञानादि रहितस्य केवलस्य आत्मनः कदापि प्रत्यक्षम् इति न संभवति इति उच्यते। तदिदं ज्ञानं मानसप्रत्यक्षम् इत्युच्यते। नाम अहम् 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 अहं विषयकं यद् ज्ञानमुच्यते प्रत्यक्षरूपं तत्सर्वं मानसप्रत्यक्षम् इति उच्यते। चाक्षुषाद्यनुभवजन्य संस्कार सहकारेण मनः स्मरणात्मकं ज्ञानमपि उत्पादयति। तथा च इंद्रियेण यत् ज्ञानं जायते तस्य प्रत्यक्षम् अथवा अनुभवः इति संज्ञा। नाम तस्यैव इदानीं किञ्चित् अस्माभिः दृष्टम् अनन्तरं च स्मर्यते, तदेव स एव विषयः स्मर्यते। तदा च स्मरणम् इति किञ्चित् अस्ति। इदं स्मरणं प्रत्यक्षापेक्षया भिन्नमस्ति। तर्हि इदं स्मरणमपि केन इन्द्रियेण जायते इत्युक्तौ मनोरूपेणेन्द्रियेणैव जायते इति उच्यते। सः गजः तत्र आसीत् इत्यादि स्मरणस्य आकारः तदेव उच्यते। पूर्वं सः गजं दृष्टवान्, अनन्तरं कश्चित् प्रश्नं कृतवान्, किं कुत्र गजः अस्ति इत्युक्तौ सः तत्र आसीत् गजः इति सः वदति। किं कथं स्मृत्वा यत् पूर्वं दृष्टवान् गजं ततो स्मृत्वा सः पुनर्वदति तत्र आसीत् गजः इति। तथा च इदं स्मरणमपि केन जायते? मन इन्द्रियेणैव जायते इति अत्र उच्यते। यथा आन्तरसुखादिप्रत्यक्षस्य मनः कारणं भवति तथा बाह्येन्द्रियैः ज्ञाने जननीये मनः सहकारी भवति। इदमेव मया पूर्वमुक्तं। बाह्येन्द्रियैरपि ज्ञानप्रत्यक्षे जननीये मनः तत्र उपकारी सहकारी भवति। आत्मा मनसा संयुज्यते, मनः तत्तदिन्द्रियैः संयुज्यते, इन्द्रियाणि च अर्थैः संयुज्यते, ततः बाह्येन्द्रियैः ज्ञानमुत्पद्यते इति अयं क्रमः। आत्मा मनसा संयुज्यते, मन इन्द्रियेण, इन्द्रियमर्थेन ततः प्रत्यक्षम् इत्यस्ति प्रक्रिया। नाम प्रथमम् आत्ममनस्संयोगः अपेक्षते, तदुत्तरम् इन्द्रियमनस्संयोगः अपेक्षते, तदुत्तरम् इन्द्रियविषयसंयोगः अपेक्षते, तदुत्तरमेव प्रत्यक्षं बाह्येन्द्रियेण प्रत्यक्षं ज्ञानम् उत्पद्यते इति एवं रीत्या क्रमः निर्धारितः अस्ति। अस्यां नाम अस्मिन् क्रमे यस्य एकस्यापि अन्यतरस्य यदि अभावः स्यात् तर्हि प्रत्यक्षं नैवोत्पद्यते। यदि आत्ममनसंयोगः नास्ति चेदपि ज्ञानमेव नोत्पद्यते, प्रत्यक्षं तु ज्ञानसामान्यं प्रति आत्ममनस्संयोगः कारणम् असमवायिकारणम् इति उच्यते। एवं इन्द्रियमनस्संयोगः अपि अपेक्षते। पूर्वमुक्तम् अन्यत्र मनाभुवन् नाम मैण्ड् आब्सेण्ट् इत्युच्यते। बाडी प्रेजेण्ट् मैण्ड् आब्सेण्ट् इत्युच्यते खलु। इदं बाडी मैण्ड् आब्सेण्ट् नाम मैण्ड् नाम किम्? मनः मैण्ड् आब्सेण्ट् इत्यस्य कः आशयः? मनसः इन्द्रियेण सह सम्बन्धः नास्ति, तर्हि इन्द्रियमनस्संयोगो नास्ति, तदापि प्रत्यक्षं नोत्पद्यते। यदि इदं द्वयमस्ति किन्तु इन्द्रियस्य विषयेण अर्थेन नाम विषयेण सह सम्बन्धः न स्यात् तर्हि तत्र तदापि प्रत्यक्षं नैव जायते। अतः इदं त्रयम् अत्यन्तम् आवश्यकम् इति ज्ञायते। चक्षुः स्वविषयैः रूपादिभिः सन्निकृष्टमपि कदाचित् ज्ञानं नोत्पादयति। एवं दृष्टं कदाचित् मनसः अन्यत्र व्यापकत्वात्। मनसि तु किञ्चित् अन्यस्य विषये एव चिन्तनं करोति, तर्हि पुरतः यदि विषयः अस्ति चेदपि इन्द्रियेण तद्विषयस्य प्रत्यक्षं न जायते। किमर्थमित्युक्तौ मनः अन्यत्र अस्ति, तर्हि इन्द्रियमनस्संयोगः नास्ति इत्यतः तत्र प्रत्यक्षं नोत्पद्यते इत्युच्यते। एवं यदा मनः श्रोत्रेन्द्रियेण सन्निकृष्टं तदा केवलं शाब्दज्ञानम् उत्पद्यते, चाक्षुषज्ञानं नोत्पद्यते। इदमस्ति। इदानीम् इयर्फोन्स् संस्थाप्य अस्माभिः बहु कार्यं क्रियते, तदा अग्रे यदस्ति यदि सम्यक् किमपि गानम् आगच्छति तस्य किं रोचते इति चिन्त्यतां, तर्हि तत्रैव ध्यानं नाम मनः तत्रैव अस्ति, तर्हि पुरतः कश्चित् आगत्य गच्छति चेदपि तत् मनसि नैव गच्छति। किमर्थं? तर्हि तस्य शाब्दज्ञानमेव जायते, नाम श्रोत्रेन्द्रियेण श्रावणप्रत्यक्षमेव तस्य जायते, न तु चक्षुरिन्द्रियेण चाक्षुषप्रत्यक्षं जायते। किमर्थं? मनसः श्रवणेन्द्रियेण सह मनः श्रवणेन्द्रियेण सह सम्बद्धमस्ति, संयुक्तमस्ति। अतः तत्र श्रोत्र मनस्संयोगः अस्ति, न तु चक्षुर्मनस्संयोगः। अतः श्रोत्रेन्द्रियेण यत् प्रत्यक्षं श्रावणं जायते तदेव जायते तस्य, न तु चाक्षुषप्रत्यक्षं
जायते। एवं यदा मनः श्रोत्रेण सन्निकृष्टं तदा केवलं शब्दज्ञानम् उत्पद्यते, चाक्षुषज्ञानं नोत्पद्यते। छात्रः यस्मिन् क्षणे पाठं शृणोति तस्मिन् क्षणे अध्यापकं न पश्यति। श्रवणकाले मनः श्रोत्रेण संयुज्यते न चक्षुषा, अतः एकस्मिन्नेव क्षणे द्वयेन ज्ञानं नोत्पद्यते। तथा च युगपत् इन्द्रियद्वयेन इन्द्रियप्रत्यक्षद्वयम् उत्पद्यते। नाम युगपत् नाम एकस्मिन्नेव क्षणे, नाम तत्र क्षणविलम्बः स्यात्, तदा एव उपपद्यते। अत एव मनः अणु इति स्वीकृतम्। अणु नाम एकस्मिन्नेव क्षणे ज्ञानद्वयं नोत्पद्यते इति नियमम् आधृत्यैव मनसः अणुत्वं साध्यते नैयायिकैः। अयोगपद्याज्ञानानां तस्याणुत्वम् हेष्यते इति कारिकावली। तथा च इदमेव तत्र कारणम् इति उपपाद्यते। तेन ज्ञानानाम् अयोगपद्यम्, अयोगपद्यं नाम युगपद अनुत्पद्यमानत्वं। युगपत् नाम एके सह इति, नाम एकस्मिन्नेव क्षणे अनुत्पद्यमानत्वम्, उत्पत्तिशीलरहितत्वम् इदमेव तत्र ज्ञानानाम् अस्ति इति उच्यते। तच्च मनः सुषुप्तिकाले पुरीतन्नाडीं प्रविशति। इदानीं सुषुप्तिः नाम का इत्युक्तौ सर्वेषामपि अवस्थात्रयं विद्यते। किं जाग्रदवस्था, स्वप्नावस्था, सुषुप्त्यवस्था इति। जाग्रदवस्था नाम इदानीम् अस्माभिः सर्वैरपि जाग्रदवस्थायां स्थियते। नाम जाग्रदवस्थायां बहिरिन्द्रियाणि सर्वाण्यपि कार्याणि कुर्वन्ति, अस्माभिः इदमेव जाग्रत्। स्वप्नावस्था नाम ड्रीम्, तद् ज्ञायते। स्वप्नावस्थायां बाह्येन्द्रियाणि नैव कार्यं कुर्वन्ति, किन्तु मनः एकं कार्यं करोति तदानीं स्वप्नावस्थायां। तदा अपि किञ्चिदिव ज्ञानं भवति। स्वप्ने किमपि दृश्यते खलु अस्माभिः। सुषुप्त्यवस्था नाम डीप् स्लीप् इति उच्यते आङ्ग्लभाषायां। नाम तस्याम् अवस्थायां किमपि न अनुभूयते, केनापि किमपि न अनुभूयते, सा भवति सुषुप्त्यवस्था। तर्हि इदानीं पश्यन्तु, मनः अस्ति अणु, मनः अणु अस्ति, आत्मा तु विभुरस्ति, नाम सर्वत्र व्यापृतः इत्युच्यते। ज्ञानसामान्यं प्रति किं कारणमित्युक्तौ आत्ममनस्संयोगः कारणमित्युच्यते। तर्हि मनः तु मूर्तं, विभुत्वं नाम किमिति पूर्वमुक्तं, सर्वमूर्तद्रव्यसंयोगित्वमिति मूर्तत्वं नाम इति विभुत्वं नाम पूर्वमुक्तं। तर्हि मनः मूर्तं चेत् आत्मा च विभुश्चेत् तर्हि आत्मनसोः सर्वदा सम्बन्धः अस्ति खलु। तर्हि सुषुप्तिकाले ज्ञानं किमपि नोत्पद्यते इति कथम् उपपादयितुं शक्यते। जागृतावस्थायां तु यत्किञ्चित् ज्ञानम् उत्पद्यते, स्वप्नावस्थायामपि यत्किञ्चित् ज्ञानम् उत्पद्यते इति सम्यक् अस्ति, किन्तु सुषुप्त्यावस्थायां कुतः किञ्चित् ज्ञानं नोत्पद्यते, कारणं तु अस्ति खलु इति चेत् अत्रोच्यते सुषुप्तिर्नाम पुरीतत् इति नाडीविशेषः। पुरीतन्नाडी इति उच्यते। पुरीतन्नाड्यां यदा मनः प्रविशति तदा सुषुप्तिः इति नैयायिकानां सिद्धान्तः। पुरीतन्नाड्यां यदा मनः प्रविशति तदा सुषुप्तिः। तर्हि पुरीतन्नाड्यां यदा मनः अस्ति तदा यद्यपि आत्ममनस्संयोगः विद्यते तथापि तत्र ज्ञानं नोत्पद्यते। अत एव सुषुप्त्यवस्थायां न किञ्चित् अनुभूयते इति उच्यते। तच्च मनः सुषुप्तिकाले पुरीतन्नाडीं प्रविशति तदानीं किमपि ज्ञानं न जायते। पुरीतद् बहिर्देशावच्छेदः, नाम पुरीतन्नाड्यपेक्षया अन्यस्मिन् देशे यदा मनः विद्यते तदा आत्मना सह तस्य सम्बन्धः यदा भवति तदा तु तत् सह सम्बन्धः, सह संयोगः ज्ञानं प्रति कारणं, ज्ञानम् उत्पादयितुं समर्थं भवति इति उच्यते। आत्मनस्संयोगः ज्ञानकारणं। निद्राकाले एतादृशसंयोग अभावात् ज्ञानं नोत्पद्यते। अणुत्वादेव मनः नित्यम्। अणुः इत्युक्तं तच्चैकम् अणु इत्युक्तौ परमाणुः नित्यः, तद्वदेव अणुत्वात् मनः अपि नित्यमेव। परमाणुरूपं परममहच्च द्रव्यं नित्यं, नाम परमाणुत्वं, परमाणुपरिमाणं यस्य भवति, परममहत्परिमाणञ्च यस्य भवति, तयोर्द्वयोः नित्यत्वम् अङ्गीकर्तव्यम्। एवञ्च अत एव आकाशकालदिगात्मनां तु परममहत्परिमाणवत्वात् नित्यत्वं, पृथिव्यप्तेजो वायुमनसां परम अणुपरिमाणवत्वात् नित्यत्वम् इति तत्र ज्ञातव्यं। तथा च नित्यद्रव्याणि कानि इत्युक्तौ पृथिव्यप्तेजो वायुपरमाणवः, मनः, आकाशादि पंचकम् इति ज्ञातव्यम्।
मध्यमपरिमाणोप उपेतन्तु अनित्यमिति न्यायसिद्धान्तः। मध्यमपरिमाणं नाम किं? यस्य अत्यन्तं अणुपरिमाणं नाम परमाणुपरिमाणम् एवं परममहत्परिमाणम् एतदतिरिच्य यत् परिमाणमस्ति तस्य मध्यमपरिमाणमिति संज्ञा। यद्यद् मध्यमपरिमाणं तद् अनित्यम् इति व्याप्तिः। एवं रीत्या तदेवं निरूपितानि द्रव्याणि। तथा च अनेन द्रव्याणां निरूपणं साकल्येन समाप्तमस्ति।